नमस्ते प्रिय प्रेक्षकाः समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्यस्य षोडशतमविधानसभायाः मुख्यमन्त्रीपदम् आरुह्य श्री वी सतीशन् महोदयः मे मासस्य 18 दिने एव अस्य सत्यशपथं समभवत्। महोदयेन साकं च 20 मन्त्रिणः अपि अधिकारसोपाने आरुरुहुः। श्री वी सतीशन् महोदयः सार्वजनिकप्रशासनं वित्तकार्यं नवनिस्थानपदवीं च आवहति। विविधमन्त्रिणां स्थानमानानि भाविनि दिनेषु झटित्येव निश्चयेयुः। मन्त्रिणां मध्ये द्वितीयः श्री रमेश चेन्नित्तला महोदयः गृह विजिलेन्स् मन्त्रिस्थानम् आवहति। मन्त्रिभ्यः औद्योगिकभवनानि च अदात्। मुख्यमन्त्रिणः श्री वी सतीशन् महोदयस्य क्लिफ् हौस् इति औद्योगिकवसत्याः समीपे एव पम्बा इति भवनं श्री रमेश चेन्नित्तला महोदयार्थं दत्तः अस्ति। भवनविषये च मन्त्रिणाम् अन्ते भिन्नस्वराः एव वर्तन्ते। KSRTC अथवा केरळराज्यपरिवहनसङ्घस्य बस् यानेषु महिलाभ्यः प्रख्यापिताः निःशुल्कयात्रापद्धतिः कथं करिष्यतीति विषये आगामिनि दिने उन्नतकर्मकराणाम् अधिवेशनमाहूय केरळपरिवहनसङ्घः ओर्डिनरी लिमिटेड् स्टॉप फास्ट पैसेंजर बस् यानेषु निःशुल्कयात्रा अनुवदनीया इति एव सर्वकारस्य निर्णयः। प्रतिदिनं च परिवहन बस् यानेषु 12 लक्षाः स्त्रीयात्रिकाः सञ्चरन्तीति ज्ञायन्ते। एतदर्थं प्रतिमासं 60 कोटि रूप्यकाणि केरळसर्वकारः परिवहनसङ्घं प्रति दातव्यानि। अतीतदिने सम्पत्स्यमानात् अधिवेशनात् परं भाविपद्धत्यः आविष्कुर्वन्ति। धन्यवादः।